श्रीगुरुभ्यो नमः। हरिः ओम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। श्रीमध्वाचार्यगुरवे नमः। श्रीविक्रमपण्डिताचार्यगुरवे नमः। नौ ऐ एम् जस्ट् रिसैटिङ्ग् अप् टु वाट् यू हव् डन्। अथ श्रीनखस्तुतिः पान्त्वस्मान् पुरुहूतवैरि बलवन्मातङ्गमाद्यद्घटा कुम्भोच्छाद्रिविपाटनाधिकपशुप्रत्येकवज्राजिता श्रीमत्कण्ठीरवास्य प्रततसुनखराधारितारति दूरा प्रध्वस्तध्वान्तशान्तप्रवृतमनसा भाविता नाकिवृन्दैः लक्ष्मीकान्तसमं ततोऽपि कलयन् नैवेशितुस्ते समं पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसायोष्टमायद्रोशोत्करदक्षनेत्र कुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिताः ब्रह्मेशशक्रोत्कराः। इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिता श्री नृसिंहनखस्तुतिः। ॐ श्रीमद्विष्वङ्घ्रिनिष्ठा अतिगुणगुरुतम श्रीमदानन्दतीर्थत्रैलोक्याचार्य पादोज्ज्वलजलजसत्पांसवोऽस्मान् पुनन्तु वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दुः ज्योत्स्नाभद्रस्मितश्रीधवलित ककुभा प्रेमभारम्बभारः उत्कण्ठाकुण्ठकोलाहलजवविदिताजस्र सेवानुवृद्धः प्राज्ञात्मज्ञानः धूतान्धतमसः सुमनो मौलिरत्नावलीनः प्रत्युद्रेकावघाटप्रघटलसघटकार सङ्घृष्यमाणप्रान्तप्राज्ञाङ्घ्रि पीठोत्थितकनकरजः पिञ्जरारञ्जिताशाः जन्माधिव्याध्युपाधि प्रतिहतिविरहप्रापकाणाङ्गुणानाम् अग्र्याणामर्पकाणां चिरमुदितचिदानन्दसन्दोहदानाम् एतेषाम् एष दोषप्रमुषितमनसां द्वेषिणां दूषकाणां दैत्यानामर्थिमं मन्धेतमसि तत विदधतां संस्तवेनास्मि शक्तः अस्यावश्व आविष्कर्तुकामं कलिमलकलुषे अस्मिञ्जरे ज्ञानमर्गं वन्द्यं चन्द्रेन्द्र रुद्रद्युमणिफणिवयोः नायकद्यौ विहाज्य मध्वाख्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारं पातारं पारमेष्ठ्यं पदमपविदः प्राप्तुरापन्नपुंसाम् विद्युत्प्रचण्डां निजरुति निकरव्याप्त लोकावकाशो बिभ्रद्भीमो भुजयोर्भ्युत दिनकराभाङ्गदाढ्यप्रकाण्डे वीर्योद्धार्याङ्गदग्र्यागदाग्र्यामयमिह सुमतिं वायुदेवो विदध्यात् अध्यात्मज्ञाननेता यतिवरमहितो भूमिभूषामणिर्मे संसारोत्तापनित्योपशमद सदयस्नेहः साम्बुपूर प्रोज्यद्विद्यानवद्यद्युतिमणिकिरणश्रेणि सम्पूरिताशः श्रीवत्साङ्काधिवासोचित तर सरल श्रीमदानन्दतीर्थ क्षीराम्बोधिर्विभन्द्यात् भवदन अनभिमतं भूरि विभूतिहेतुः मूर्धन्येषोऽञ्जलिर्मे दृढतरमहिते बध्यते बन्धपाशः क्षेत्रे धात्रे सुखानां भजति भुवि भविष्यद्विधात्रे द्युभर्त्रे अत्यन्तं सन्ततं त्वं प्रतिशपयुगे हन्त सन्तापभाजाम् अस्माकं भक्तिमेकां भगवत
उदते माधवस्याथवायो साभ्रोष्णाभिसुशुभ्र प्रभ अभयनभो भूरि भूभृद्विभूति भ्राजिष्णुर्भूर्भाणां भवनपिविभो अभेदि बभ्रवे बभूवे येनाभ्रो विभ्रमस्ते भ्रमयतु सुभृशम् बभ्रुवद्दुर्भृताशान् भ्रान्तिर्भेदावभासस्त्विति भवभयमपि भूः भुक्ष्यतो मायि भिक्षून् ये अयेमं भावं भजन्ते सुर मुख सुजनाराधितं ते तृतीयं भासन्ते भासुरैस्ते सहचरचरितैः श्रीमतैः श्रीमरैरुवाचारुवेषाः वैकुण्ठे कण्ठलग्न स्थिरसुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचभरसुलभाश्लेष सम्मोदसान्द्राः आनन्दान् मन्दमन्दा ददति हीमरुतः कुन्दमन्दार नन्द्यावर्तामोदान्दधानां मृदुपदमुदितोद्गीतकैः सुन्दरीणां वृन्दैरावन्द्य मुक्तेन्वहि मदनहीन्द्र हि देवेन्द्रसेव्ये मौकुन्दे मन्दरेऽस्मिन् अविरतम् उदयन् मोदिनी मोदिनां देवदेवा उत्तप्ताच्युत्कटपिटु प्रकट कटकटध्वानसङ्घट्टनोद्यद्विद्युद्व्यूढस्फुलिङ्ग प्रखरविकिरणोत्कथिते बाधितांगान उद्गाढं पत्यमानातमसि ततैतः किंकरैः पंकिलेते पंक्तिर्ग्राम्णां गरिम्णां ग्रपयति भवद्वेषिणो विद्वदाद्य अस्मिन्नस्मद्गुरूणां हरिचरणचिरध्यान सन्मङ्गलानां युष्माकं पार्श्वभूमिं धृतरणरणिका स्वर्गिसेव्या प्रपन्नः युस्तूदास्ते सास्तेद्धि भवसुलभक्लेश निर्मूकमस्त प्रायानन्दं कथञ्चिन्नवस न वसति सतं पञ्चकष्टेति कष्टे चुक्षामान् रुक्षरक्षोरदखरनखरक्षुण्ण विक्षोभिदाक्षान् आमग्नानन्धकूपे क्षुरमुखरमुखरैः पक्षिभिर्वीक्षिताङ्गान् पूयासून् मूत्रवृष्ठा कृमिकुलकलिले तत्क्षणक्षिप्त सित्याद्यस्त्रव्रातार्तितान् त्वद्विषा उपदिशते वज्रकल्पा जलूकाः मातर्मे मातरिस्मन् पितरतुलगुरो भ्रातरिष्टाब्दबन्धो स्वामिन् सर्वान्तरात्मन् अजरजरयितः जन्म मृत्यु मृत्यावमा जन्म मृत्यामयानां गोविन्दे देहभक्तिं भवति च भगवन्नूर्जितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणमहती बृहतीं शाश्वतीमासुदेव विष्णोरत्युत्तमत्वादखिलगुणगणैः तत्र भक्तिर्गरिष्ठां संसृष्टे श्रीधराभ्याम् अमुमथ परिवारात्मना सेवकेषु यः सन्धत्ते विरिञ्चि श्वसन विहगपानन्त रुद्रेन्द्रपूर्वेषु आध्यायं तरतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्तं तत्त्वज्ञानमुक्तिभाजाः सुखयसिकी गरो गुरो योग्यतः तारतम्यात् आधत्से मिश्रबुद्धिं त्रिदिव निरयभूगोचरान्नित्य बद्धान्ताविश्रान्धकादि काख्ये तमसि सुबहुलं दुःखयसि अन्यथाज्ञान् विष्णोराज्ञाभिरित्थं श्रुतिशत इतिहासादि चाकर्णयामः 17th वन्देहं हनूमानिति महितमहापौरुषो बाहुशाली ख्यातस्तेऽग्र्यवतारः सहितैह
बहु ब्रह्मचर्यादि धर्मैः सस्नेहानां सहस्वान हर हर हितं निर्दहं देहि देहभाजां अम्हो मोहापो यः स्पृहयति महतीं भक्तिमद्याभिरामे 18 प्राक् 50,000 व्यवहितमहितं योजनैः पर्वतं तं यावत् सञ्जीवनाद्यौषधनिधिमधिक प्राणाल प्राणालङ्कामनीषी अनीषीः अद्राक्षी उत्पतन्तं तत उत गिरिम् उत्पाटयन्तं गृहीत्वा यान्तं खे राघवाङ्कौ प्रणमपि तदैकक्षणे त्वां हि लोकः क्षिप्तः पश्चात् सलीलं शतमतुलमते योजनानां स उच्चस्त्वात् विस्तारवांश्चापि उपलव इव व्यग्र बुद्ध्या त्वयातः स्वस्थान स्थिता अतिस्थिर शकल शिलाजाल संश्लेषनष्टत् छेदाङ्कः प्रागिनाभूत् कपिवर वपुषस्ते नमः कौशलाय दृष्ट्वा दुष्टाधिपोरः स्फटित कनक सत्वर्म कृष्टास्थिकूटं निष्पिष्टं हाटकाद्रिप्रकटतट तटाकातिशङ्कोजनोऽभूत् येनाजौ रावणारि प्रियनटनपटुः मुष्टिरिष्टं प्रदेष्टुं किं नेष्ठे मे सतेष्टा पदकटकतटकोटिभामृष्टकाष्ठ।